सर्वेपि शब्दाः यदि व्युत्पन्नाः तर्हि सर्वे कृदन्ताः भवेयुः। तर्हि कृदन्तत्वादेव प्रातिपदिकसंज्ञा सर्वेषां सिद्ध्यति। परन्तु आचार्यः किं कृतवान्, अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति प्रथमं सूत्रं कृतवान्। तेन किं ज्ञायते, सर्वेषामपि शब्दानां व्युत्पत्तिः इति पक्षः आचार्यस्य न इष्टः इति तेन ज्ञायते। तथापि तदर्थम् एका परिभाषा विद्यते, उणादयः अव्युत्पन्नानि प्रातिपदिकानि इति। अत्र अतः कृकमि कंस इति एकं सूत्रं। तत्र अतः कृ कमि कमि इति कं धातुः तत्र निर्दिष्टः। तस्मिन्नेव सूत्रे कंस इति शब्दोपि निर्दिष्टः। तत्र सत्वं विधीयते। अतः कृकमि इत्यत्र कमि इति धातुः अपि निर्दिश्यते कंस इति शब्दोपि निर्दिश्यते। तत्र सर्वेषां व्युत्पत्तिः इति पक्षे सर्वेषामपि शब्दानां सर्वेभ्यः अपि तत्र सर्वेषामपि शब्दानां व्युत्पत्तिप्रदर्शनाय पाणिनिशास्त्रे अष्टाध्याय्यां सर्वेपि प्रत्ययाः न विहिताः। इत्युक्ते पाणिनिशास्त्ररीत्या अष्टाध्यायीरीत्या केवलम् अष्टाध्यायीम् आधारीकृत्य यदि पश्यामः तर्हि सर्वेषामपि शब्दानां व्युत्पत्तिः न सिद्ध्यति। यदि सर्वेषामपि शब्दानां व्युत्पत्तिः सिद्ध्येत् तर्हि तदर्थम् अन्यः कश्चन ग्रन्थः आदरणीयः। स एव ग्रन्थः उणादिशास्त्रम् इति उच्यते। उणादि इत्युक्ते तस्मिन् ग्रन्थे उण् इति प्रत्ययः उण् इति एकः प्रत्ययः प्रथमः अस्ति। उणादयः प्रत्ययाः एवञ्च उण् आदयः प्रत्ययाः येन शास्त्रेण विधीयन्ते तत् शास्त्रम् उणादिशास्त्रम् अथवा तत् सूत्रजातम् उणादिसूत्रम् इति उच्यते। इदानीं पश्यन्तु, वायुः इति पदं विद्यते। पायुः, वायुः, कारुः इति। तत्र वा इति वा गतिगन्धनयोः इति धातुः। तस्मात् वा धातोः परत्र यदा उण् प्रत्ययः स्वीक्रियते तदानीं वायुः, तद्वदेव पायुः इत्येवं रूपं सिद्ध्यति। अष्टाध्यायी रीत्या तावत् वायु पायु इति एतेषां शब्दानां व्युत्पत्त्यर्थं कोऽपि प्रत्ययः नास्ति। तर्हि पाणिनि अष्टाध्यायी दृष्ट्या वायु पायु इत्यादि शब्दाः अव्युत्पन्नाः, उणादिशास्त्रदृष्ट्या एते शब्दाः व्युत्पन्नाः इति ज्ञायते। तत्र उणादिग्रन्थे उणादिसूत्रेषु उणादिशास्त्रमपि आचार्यपाणिनिकर्तृकमेव इति एकः पक्षः अस्ति। उणादिशास्त्रमपि तत्र दशपाद्युनादि पञ्चपाद्युनादिशास्त्रम् इति एवं तत्र भेदः अस्ति। भवतु, तत्र उणादिशास्त्ररीत्या ये प्रत्ययाः सिद्धाः तान् प्रत्ययान् आचार्यः पाणिनिः अङ्गीकरोति वा इत्युक्ते, स्वशास्त्ररीत्या अष्टाध्यायी रीत्या वायुशब्दः अव्युत्पन्नः, परन्तु उणादिशास्त्ररीत्या वायुशब्दः व्युत्पन्नः। पाणिनिः उणादिशास्त्ररीत्या सिद्धान् वायु इत्यादि शब्दान् व्युत्पन्नत्वेन स्वीकरोति वा अव्युत्पन्नत्वेन स्वीकरोति वा? वायु इत्यादि शब्दान् उणादिशास्त्ररीत्या व्युत्पन्नाः इति कृत्वा तान् व्युत्पन्नत्वेन स्वीकरोति वा,
अथवा स्वशास्त्रे तेषां विधायकप्रत्ययाः नास्ति इति कृत्वा अव्युत्पन्नत्वेन स्वीकरोति वा इति संशयः। एवम् एकः संशयः। उणादिशास्त्रं पाणिनिः अङ्गीकरोति वा इत्युक्ते सामान्यतया सः अङ्गीकरोति। यदि कस्यचित् एवम् अभिप्रायः अस्ति तर्हि अस्तु नाम इति सः वदति। उणादयः बहुलम् इति वदति। एवञ्च उणादिशास्त्रमिति यत् पृथक् विद्यते तत्र विद्यमानान् प्रत्ययान् सामान्यतया निर्दिश्य उणादयो बहुलम् इति पाणिनिसूत्रं। तेषां प्रत्ययानां सामान्यतया ते बहुलं भवन्ति इति तादृशरीत्या तेषाम् अङ्गीकारं कृतवान्। तर्हि अस्माकं संशयः उणादिशास्त्ररीत्या ये व्युत्पन्नाः तान् व्युत्पन्नत्वेन स्वीकरोति वा न वा इति अस्माकं संशयः। तत्र कंस इति एकः शब्दः, सः कम् इति धातोः उपरि उणादिशास्त्ररीत्या यदि सा इति एकं प्रत्ययं निक्षिपामः तर्हि कंस इति अयं शब्दः निष्पद्यते। एवञ्च उणादिशास्त्ररीत्या निष्पन्नः उणादिशास्त्ररीत्या व्युत्पन्नः शब्दः कंसः इति। अतः कृकमि कंस कुम्भपात्र कुशाकर्णीष्वनव्ययस्य इति सूत्रे कृ कमि इति कं धातुः अस्ति, कंस इति कंसशब्दः अपि अस्ति। अस्माकं संशयः कमि इति यदा धातुः उच्यते तदानीं तादृश धात्वादिः शब्दः अपि स्वीकर्तुं शक्यते। अतः कृ कमि कंस कुम्भ पात्र इत्यत्र कमि विद्यते, कंस इत्यपि विद्यते। किमर्थं कंस इति? कमि इत्युक्ते शुद्धः कं धातुः अपि स्वीकर्तुं शक्यते। यत्किञ्चित् प्रत्ययविशिष्टः कं धातुः सोऽपि गृहीतुं शक्यते। तर्हि अतः कृ कमि कंस इत्यत्र कंस इति व्यर्थं पाणिनिः स्वीकरोति। ज्ञायते वा? तर्हि किमर्थं स्वीकरोति इति संशयः। तेन स्वीकारेण किं ज्ञायते? पाणिनेः अभिप्रायः एवमस्ति, कंसधातुः उणादिशास्त्ररीत्या कं धातोः परत्र सप्रत्ययविधानेन निष्पन्नः, तद्रीत्या सः व्युत्पन्नः, मद्रीत्या तावत् सः अव्युत्पन्नः एव। इत्युक्ते कंस इति धातुः पूर्वः भागः कम् इति धातुः विद्यते। कंस इति शब्दे पूर्वः भागः धातुः कम् इति धातुरूपः विद्यते इति एवं विवेचनमेव मया न अङ्गीकृतम् अष्टाध्यायीदृष्ट्या। तर्हि कंस इति पृथक् अव्युत्पन्नं पदं, तत्र धातुः कं धातुः प्रत्ययः इति कोऽपि नास्ति। तर्हि अतः कृकमि इत्यत्र कम् इत्युक्ते अष्टाध्यायी विहित प्रत्यय विशिष्ट कं धातुः ग्रहीतुं शक्यते। तत्र कोऽपि तत्र घञ् कामः इति अस्ति। पाणिनिरीत्या तावत् कामः इत्यत्र कं धातुः घञ् प्रत्ययः, सः व्युत्पन्नः। एवञ्च कम् इत्युक्ते एव कामः इत्यपि स्वीकर्तुं शक्यते अयस्कामः इत्यादिषु। परन्तु कंस तावत् कं धात्वादिः नास्ति। कस्य रीत्या? अष्टाध्यायी रीत्या पाणिनिरीत्या कं धात्वादिः नास्ति। तर्हि अतः कृकमि कंस इत्यत्र कंस इति शब्दं यदि सः न उच्चरति पाणिनिः तर्हि किं भवेत्? कंसशब्दे परे सत्वं न भवति। अस्माकं तावत् कंसशब्दे परेपि सत्वम् इष्टम्, अतः पृथक् स्वीकरोति कमि कंस इति। एवञ्च कमेः पृथक् कं धातोः अपेक्षया पृथक् कंस इति शब्दनिर्देशात् ज्ञायते उणादिशास्त्ररीत्या ये शब्दाः व्युत्पन्नाः कंस आदयः ते सर्वे मद्रीत्या अव्युत्पन्नाः एव। अव्युत्पन्नत्वात् कमिग्रहणेन कंस इति शब्दः न गृहीतुं शक्यते। तर्हि कंसशब्दपरे यदि सत्वं तर्हि पृथक् निर्देष्टव्यम् इति कृत्वा एव पृथक् निर्दिशति। एवञ्च पृथक् निर्देशः एव अस्याः पृथक् निर्देशेन किं ज्ञायते? उणादयः
अव्युत्पन्नानि प्रातिपदिकानि अतः कृकमि इत्यत्र कमिग्रहणेन सिद्धे कंसग्रहणं व्यर्थम् अतः व्यर्थम् एवञ्च ग्रहणस्य वैयर्थ्यपरिहाराय इयं परिभाषा अङ्गीकर्तव्या उणादयः इदानीं परिभाषार्थं वदामि उणादयः इत्युक्ते उणादिप्रत्ययाः परन्तु अत्र अव्युत्पन्नानि प्रातिपदिकानि इति उच्यते एवञ्च उणादयः इत्यस्य एवम् अर्थः वर्णनीयः उणादयः नाम उण् प्रकृत्यादिक उण्णन्ताः शब्दाः इति उण् वायु इत्यत्र वायु उकारः उण् प्रकृतिः का नाम वा धातुः उण् प्रकृत्यादिकः उण्णन्तः शब्दः कः वायुः एतादृशशब्दाः वायुः पायुः जारुः इत्यादयः शब्दाः उणादयः नाम उण् प्रकृत्यादिक उणादिप्रकृत्यादिक उणाद्यन्ताः शब्दाः उणादिप्रत्ययानां याः प्रकृतयः तत्प्रकृत्यादिकाः तद् उणादिप्रत्ययान्ताः शब्दाः इत्युक्ते समुदायः यत्ते सर्वेपि अव्युत्पन्नानि प्रातिपदिकानि पाणिनिरीत्या अव्युत्पन्नानि एव एवञ्च एतादृशपरिभाषा स्वीक्रियते एवञ्च पाणिनिरीत्या कंस इति पृथक् शब्दः कम् इति धातुः अन्यः कं धातुः कंस इत्यत्र विद्यते इति नाङ्गीकरोति पाणिनिः एवञ्च कम् इति पृथक् ग्रहणं कर्तव्यं कंस इति पृथक् सः वदेत् इति ज्ञायते एवञ्च तद्ग्रहणं व्यर्थं नास्ति इदमेव अस्याः ज्ञापकम् इति कैयटादयः एवञ्च इदमेव ज्ञापकम् इत्युक्ते उणादयः अव्युत्पन्नानि प्रातिपदिकानि इति इयम् एका परिभाषा अस्ति सा परिभाषा पाणिनिव्याकरणे इष्टा इत्यत्र किं ज्ञापकम् इत्युक्ते एतदेव ज्ञापकम् अतः कृकमि सूत्रे कम् इति एतदपेक्षया पृथक् कंस इति निर्देशः एव ज्ञापकः निर्देशः व्यर्थः सन् एनां परिभाषां ज्ञापयति एवञ्च परिभाषायाम् अङ्गीकृतायां वैयर्थ्यं न भवति इति कंसेस्तु न कंसः अनभिधानात् तदनन्तरं ननु कंस इति शब्दः कं धातोः निष्पन्नः इति अङ्गीकारे एव कः प्रश्नः भवेत् कम् इति धातुना एव कंसशब्दस्य ग्रहणं भवितुमर्हति इति प्रश्नः भवेत् कंस इति शब्दः कं धातोः न उत्पन्नः व्युत्पन्नः अपि तु कंस इत्येव एकः धातुः तस्मात् धातोः उत्पन्नः सः इति अङ्गीकारे कं धातुः अन्यः कंस इति कंस धातु प्रकृतिकः सः अन्यः इति कारणात् कम् इत्यनेन कंस इत्यस्य ग्रहणं सदा न प्रसक्तम् इति कारणात् पृथक् उच्चारणम् इति वक्तुं शक्नुमः किल एवञ्च एतादृशप्रश्नः एव अत्र न उदीयात् कः प्रश्नः कम् ग्रहणेन उणादिरीत्या व्युत्पन्नस्य कंसशब्दस्य ग्रहणं भवति इति न भवति प्रश्नः एव नायाति किं कारणम् इत्युक्ते कंस इति उणादिरीत्या कं धातोः उपरि सप्रत्ययविधानेन न निष्पन्नः अपि तु कंस इत्येव धातुः अतः कम् इति अन्यः धातुः कंस इति अन्यः धातुः इति वक्तुं शक्नुमः किल इति एकः पृच्छति तदानीं वदति ननु कंस इति एकः शब्दः लोके प्रयोगे विद्यते किल सः शब्दः कं धातोः व्युत्पन्नत्वेन एव अभिधानं व्यवहारः विद्यते कंस धातोः निष्पन्नः सः इति न व्यवहारः विद्यते कंसेस्तु न कंसः अनभिधानात् प्रत्ययस्य लुक् इत्यादौ भाष्ये स्पष्टा प्रत्ययस्य लुक् इति भाष्ये एषा परिभाषा स्पष्टीकृता एवं न्वृतृचो इत्यादौ भाष्ये व्युत्पन्नानि इत्यपि पश्यतु प्रत्ययस्य लुक् इति भाष्यरीत्या तावत् अव्युत्पत्तिपक्षः साधितः अव्युत्पत्तिपक्षः साधितः परन्तु न्वृतृचौ इति सूत्रे व्युत्पत्तिपक्षः अपि भाष्यकारैः साधितः तत् कथम् इति पृच्छति न्वृतृचौ इत्यादौ भाष्ये व्युत्पन्नानि इत्यपि एवञ्च एकः एव भाष्यकारः
एकत्र तावत् एकत्र इत्युक्ते प्रत्ययस्य लुक् लोपः इत्यत्र अव्युत्पत्तिपक्षं साधयति, अन्यत्र इत्युक्ते न्वल्तृचौ इत्यत्र व्युत्पत्तिपक्षं साधयति। तर्हि किमर्थं विरोधः इति प्रश्ने विरोधं परिहरति नागेशः। तत्र न्वल्तृचौ इत्यत्र व्युत्पत्तिपक्षं साधयति किल, तत् शाकटायनादि महर्षिरीत्या, इदं शाकटायनादिरीत्या। शाकटायनादि इति किमर्थम् इत्युक्ते प्रथमम् एकः श्लोकः उक्तः, व्युत्पत्तिपक्षे ये सन्ति ते एवं वदन्ति, नाम च धातुजमाह निरुक्ते। निरुक्तग्रन्थे नाम सर्वमपि नाम इत्युक्ते सर्वमपि प्रातिपदिकं, धातुजं धातोः एव जातं, धातुं प्रकृतित्वेन आश्रित्य एव यस्य कस्यचित् प्रत्ययस्य आयोजनेन नामपदं व्युत्पाद्यते। नाम च धातुजमाह निरुक्ते व्याकरणे शकटस्य च तोकं। न केवलं निरुक्ते, शाकटायन व्याकरणे अपि एवमेव अस्ति। शकटस्य तोकं नाम अपत्यं, शिशुः। एवञ्च शकटस्य अपत्यं शाकटायनः महर्षिः। सोऽपि किम् उक्तवान्, तत्र स्वस्य व्याकरणे सर्वस्यापि नाम्नः व्युत्पत्तिः विद्यते, सर्वमपि नाम धातुजमेव इति सोऽपि वदति। निरुक्तकारः वदति, शाकटायनः वदति। यन्न पदार्थविशेषसमुत्थं प्रत्ययतः प्रकृतेश्च तदूह्यम् इति वदति। यदि पाणिनिग्रन्थेषु अपि केषांचित् शब्दानां व्युत्पत्तिः न दृश्यते, तत्र उणादिशास्त्रे अपि शाकटायनादिव्याकरणे अपि केषांचित् नाम्नां प्रातिपदिकानां व्युत्पत्तिः न दृश्यते, तर्हि किं कर्तव्यम् इति पृष्टे स्वयमेव ऊहः कर्तव्यः। कथम् ऊहः, तदेव मया इदानीम् इतः पूर्वं प्रदर्शितं। डित्थ इति विद्यते, डी इति विद्यते। धातुपाठे डीङ् इति एकः धातुः श्रूयते, स एव धातुः स्वीक्रियतां। तस्य केनापि प्रकारेण ह्रस्वः साध्यतां नाम थ इति एकः प्रत्ययः, तस्य तावत् तुट् इत्यादि आगमाः स्वीक्रियन्ताम्। इत्येवं रीत्या डित्थ डवित्थ इत्यादिषु अस्माभिः रूपं साधनीयं। तद्वदति यत् न पदार्थविशेषसमुत्थं प्रत्ययतः प्रकृतेश्च ततु ऊह्यं। प्रत्ययं दृष्ट्वा अथवा प्रकृतिं दृष्ट्वा डी इति विद्यते वा, तर्हि एतत् सदृशं धातुं स्वीकुरु। थ इति प्रत्ययः विद्यते वा, तत्सदृशं प्रत्ययं स्वीकुरु इति ऊहा कर्तव्यः इति वदति। एवञ्च तं पक्षम् अवलम्ब्य एव नुल्तृचौ इति सूत्रे भाष्यकारः तथा प्रतिपादितवान्। पाणिनेस्तु अव्युत्पत्तिपक्षः एव इति शब्देन्दुशेखरे निरूपितम्। पाणिनेः कः पक्षः इत्युक्ते अव्युत्पत्तिपक्षः एव इत्युक्ते सर्वेपि शब्दाः व्युत्पन्नाः इति न, अव्युत्पन्नाः अपि केचन शब्दाः सन्ति। एवञ्च तत्र कृदतिङ् इति कृत् संज्ञकत्वेन ये प्रत्ययाः विहिताः, तान् विना कैः अपि प्रत्ययैः कैश्चित् प्रत्ययैः तत्र व्युत्पत्तिः न साधनीया इति कस्य अभिप्रायः, पाणिनेः अभिप्रायः। अतः पाणिनेस्तु अव्युत्पत्तिपक्षः एव इति शब्देन्दुशेखरे नागेशकृत लघुशब्देन्दुशेखरे निरूपितम्। आयनेयी इति सूत्रे भाष्ये स्फुटमेतत् इत्यत्र भाष्ये एतत् स्पष्टमिति। एवम् एतत् समाप्तं। तदनन्तरं तावत् ननु देवदत्तश्चिकीर्षति इत्यादौ देवादेः सन्नन्तत्वप्रयुक्त धातुत्वाद्यापत्तिः अत आह प्रत्ययग्रहणे। इदानीं सनाद्यन्ता धातवः इति विद्यते। तत्र सनादयः 12 प्रत्ययाः। सनादि 12 प्रत्ययाः येषाम् अन्ते सन्ति ते शब्दाः सनाद्यन्ताः। सनादि 12 प्रत्ययाः इत्युक्ते 12 प्रत्ययानां मध्ये एकः अन्यतमः प्रत्ययः यस्य शब्दसमूहस्य अन्ते विद्यते, सः तत् शब्दस्वरूपं सनाद्यन्तं सन्नन्तम् इत्येवं वक्तव्यम्।
यः सन्नन्तः अथवा सनाद्यन्तः तस्य धातुः इति संज्ञा भवति, तदर्थं सनाद्यन्ता धातवः। अत्र कश्चन क्लेशः। उदाहरणं वयं किं चिकीर्षति इति वयं वदामः, कृ धातुः, कृ धातोः परत्र तावत् सन् प्रत्ययः। इदानीं सन् प्रत्ययः कृ सा इति, इदानीं कृ सा इति अयं भागः कृसन् इति अयं तावत् सन्नन्तः, एवञ्च तस्य धातुः इति संज्ञा भवति। तदनन्तरं तावत् द्वित्वादिकार्यं भवति, तत्सर्वं चिकीर्षति इत्यादि रूपसिद्धिः भवति, सः अन्यः विषयः, त्यज्यताम्। तत्र सन्नन्तः इत्युक्ते सन् अन्ते स्यात् इति अवगम्यते। आदौ कः स्यात्, आदौ अयमेव स्यात् इति नियमः नास्ति। तर्हि एकं वाक्यं विद्यते, देवदत्तश्चिकीर्षति इति एकं वाक्यं। वाक्यावधिक अन्वाख्यानं पदावधिक अन्वाख्यानम् इति अन्वाख्यानद्वयं व्याकरणशास्त्रे विद्यते। इत्युक्ते एकमेव पदं लक्ष्यत्वेन स्वीकृत्य तस्य संस्कारं यदा कुर्मः तदानीं पद अवधिक अन्वाख्यानं, पदम् एव अवधित्वेन लक्ष्यत्वेन स्वीकृत्य अन्वाख्यानं प्रक्रिया क्रियते, पदावधिक अन्वाख्यानं। वाक्यावधिक अन्वाख्यानम् इत्युक्ते एकस्मिन् वाक्ये यानि यानि पदानि सन्ति तानि सर्वाण्यपि पदानि तत्र निक्षिप्य तत्र प्रक्रिया कर्तव्या, तस्य वाक्यावधिक अन्वाख्यानम् इति। इदानीं वाक्यावधिक अन्वाख्यानं स्वीक्रियताम्। तस्मिन् पक्षे देवदत्त सु कृ सन् देवदत्तश्चिकीर्षति इति वाक्यम् इष्टं। तदर्थं प्रक्रिया अवस्थायां लक्ष्यं कथं विद्यते इत्युक्ते देवदत्त सु कृ सन् इति विद्यते। अस्याम् अवस्थायां सनाद्यन्ता धातवः इति विद्यते किल। सन्नन्तः धातुः इत्युक्ते इतः पूर्वं कृ सा इति अयं सन्नन्तः, अतः अयं धातुः, अतः तत्र द्वित्वादिकार्यं भवति संयमोः इति, तेन चिकीर्षति इति सिद्ध्यति, तथा किञ्चित् उक्तम्। इदानीं पश्यन्तु, देवदत्तसु कृ सा इति सम्पूर्णः भागः सन्नन्तः भवितुमर्हति किल। सन्नन्तशब्दस्य कः व्युत्पत्तिः, का व्युत्पत्तिः? सन् अन्ते यस्य सः सन्नन्तः, सम्पूर्णस्य अन्ते सन् विद्यते। तर्हि देवदत्त सु कृ स इति सम्पूर्णः सन्नन्तः स्यात्, सम्पूर्णस्य धातुः इति संज्ञा स्यात्। तर्हि तत्र संज्ञोः इति यदि द्वित्वं, तत्र तावत् कृ इत्यस्य द्वित्वं कृतं, चिकीर्षा इति रूपं साधितम्। अत्र देवदत्तश्चिकीर्षति इत्यत्र दे आदिः कः इत्युक्ते देव इति कृत्वा तस्य द्वित्वादिकं भवेत्। यदि सम्पूर्णः धातुः, सम्पूर्णस्य धातुसंज्ञा देवदत्त सु कृ स इत्यस्य, तर्हि तत्र किं सनाद तत्र अजादेर्द्वितीयस्य, तत्र प्रथमस्य एकाचः द्वित्वम् इति देव इति समुदायस्य द्वित्वं स्यात्। संज्ञोः इति सूत्रेण यत् द्वित्वं, तत् द्वित्वं सम्पूर्णः भागः धातुसंज्ञकः इति कृत्वा आरम्भे विद्यमानस्य द्वित्वं प्राप्नोति। तदर्थं तन्निवारणार्थम् एका परिभाषा आवश्यकी, तद्वदति। ननु देवदत्तश्चिकीर्षति इत्यादौ देवादेः, देवादेः इत्युक्ते देव इति सम्पूर्णस्य देव इति शब्दात् आरभ्य धातुत्वादि आपत्तिः, धातुत्वं स्यात्, द्वित्वं स्यात्, एतत् सर्वं स्यात्। अतः आह तन्निवृत्तये वदति प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदन्तस्य ग्रहणम्, अयमर्थः। पाणिनिशास्त्रे यदा एकः प्रत्ययः निर्दिश्यते तदानीं सः प्रत्ययः यस्मात् प्रकृतिभागात् विहितः तत् प्रकृतिभाग आदिकः तत्प्रत्ययान्तः एव शब्दः ग्राह्यः। इत्युक्ते सन् इति यदि वदति तर्हि सनादिः सन्नन्तः कश्चन शब्दः ग्राह्यः, न केवलं सन्नन्तः अपि तु सनादिः सन्नन्तः ग्राह्यः। सनादिः नाम कः? सन् प्रकृत्यादिः। सन् प्रकृत्यादिः नाम कः अर्थः? सन् प्रत्ययस्य या प्रकृतिः इत्युक्ते यं शब्दम् आधारीकृत्य, यं शब्दं पूर्वत् अवधित्वेन आश्रित्य
परत्र सन् प्रत्ययः विहितः तादृश प्रकृतिः पूर्वत्र स्यात् सः एव सन् प्रत्ययः परत्र स्यात् एवञ्च सन् प्रकृत्यादिकः सन् प्रत्ययान्तः एव ग्राह्यः तर्हि सनाद्यन्ता धातवः इत्यत्र सन् धातु एकं स्वीक्रियताम् एकः स्वीक्रियते सन् धातुः इत्युक्ते सन् प्रकृत्यादिकसन्नन्तः धातुः इत्यर्थः इत्युक्ते अयं सन् प्रत्ययः कस्मात् विहितः देवदत्त सु कृ स इति यद्यपि वाक्यम् अस्ति तथापि सन् प्रत्ययः कम् अवधित्वेन आश्रित्य प्रवृत्तः इत्युक्ते केवलं कृ इति धातुम् अवधित्वेन आश्रित्य सः विहितः एवञ्च सन् प्रत्ययस्य प्रकृतिः कृ एव न तु देवदत्त सु इत्यादिकम् एवञ्च सन् प्रत्ययस्य प्रकृतिः आदिः स्यात् सन् प्रत्ययः अन्तः स्यात् सन् प्रकृत्यादिकसन्नन्तः सन् प्रकृत्यादिकसन्नन्तस्य एव धातुः इति संज्ञा सन् प्रकृत्यादिकसन्नन्तः कः इत्युक्ते कृस इति एवञ्च कृस इत्येव धातुः अन्यत् सर्वमपि न धातुः एवञ्च द्वित्वादिकं कस्य भवति इति पृष्टे कृस इत्यत्र एव धातुः एकाचः इति सूत्रेण कृस इत्यत्र तस्य एव आदौ विद्यमानस्य द्वित्वादिकार्यं भवति एवञ्च देवदत्त सु कृ स इत्यत्र देवदत्त इत्यादेः धातुसंज्ञा नास्ति प्रत्ययग्रहणे यत्र तावत् प्रत्ययः निर्दिष्टः विद्यते तत्र प्रत्ययशब्देन सूत्रे निर्दिष्टप्रत्ययेन सूत्रे कः निर्दिष्टः सन् इति प्रत्ययः निर्दिष्टः तस्य सन् प्रत्ययस्य कः अर्थः इत्युक्ते कः अर्थत्वेन ग्राह्यः इति पृष्टे यस्मात् सः विहितः सः सन् प्रत्ययः यस्मात् विहितः तदादेः एवञ्च यस्मात् इति यच्छब्देन प्रकृतिः ग्राह्या तदादेः इत्यत्रापि तच्छब्देन प्रकृतिः ग्राह्या एवञ्च यस्मात् सन् प्रत्ययः यस्मात् प्रकृतिभागात् विहितः सः प्रकृतिभागः आदिः स्यात् तदादि तदन्तमिति तच्छब्देन प्रत्ययः ग्राह्यात् तदन्त तदादेः तदन्तस्य ग्रहणं तर्हि सन् इत्युक्ते सन् प्रकृत्यादिकसन्नन्तस्य ग्रहणं कुत्र सनाद्यन्ता धातवः इत्यत्र विद्यमान सन् शब्देन सन् प्रकृत्यादिकसन्नन्तः ग्राह्यः एवञ्च सन् प्रकृत्यादिकसन्नन्तस्य धातुः इति संज्ञा एवञ्च कृ स इत्यस्य एव धातुः इति संज्ञा इति सर्वं सिद्धं भवति तत्र तदादेः इति विद्यते किल तत्र तदादि इति शब्दः बहुव्रीहिसमासः सः आदिः यस्य सः तदादिः तस्य तदादेः सः इत्युक्ते प्रकृतिः सन् प्रत्ययस्य या प्रकृतिः विद्यते सा प्रकृतिः सः प्रकृतिभागः आदिः स्यात् कुत्र कृ स इत्यत्र स एव आदिः विद्यते यस्य इत्युक्ते सम्पूर्णस्य कृ स इत्यस्य एवञ्च यस्य समुदायस्य आदिः आद्यः सः प्रकृतिभागः तादृशः इत्युक्ते तदादिशब्देन कृ स इति समुदायः ग्राह्यः तदन्तः इत्यत्रापि सः अन्तः यस्य सः तदन्तः सः इत्युक्ते प्रत्ययः अन्तः तत्र अन्त्यः विद्यते यस्य कस्य कृ स इति समुदायस्य एवञ्च तस्य तदन्तस्य इत्युक्ते कृ स अत्र तदादिशब्दस्य तदन्तशब्दस्य इति उभयोः अपि एकः एव अर्थः एवं रीत्या प्रकृते चिकीर्षति देवदत्तश्चिकीर्षति इत्यत्र वाक्यावधिक अन्वाख्यानपक्षे अपि कृ स इति अस्य एव धातुः इति संज्ञा सम्पूर्णस्य धातुसंज्ञा न भवति ततः परं किञ्चित् पश्यामः